हम् उदीरतामवर उत्परास उन्मध्वमाः पितरः सौम्यासः असुं य ईयूरवृकारितज्ञास्ते नो वन्तु पितरो हवेखो अङ्गिरसो नः पितरो नवक्वा अथर्वाणो भृगवः सौम्यासः ते काम्बयगुं सुमधौ यज्ञियानामपि भद्रेशो मनसे श्यामान् आयन्तु नः पितरः सौम्यासोऽग्निष्वाभ्यः स्वाहा श्नावभ्यः स्वाहा ॐ स्तभ्यः स्वाहा ॐ स्तभ्यः स्वाहा ॐ मजभ्यः स्वाहा ॐ मजभ्यः स्वाहा ॐ रेतसे स्वाहा ॐ वायवे स्वाहा ॐ आयसाय स्वाहा ॐ संयसाय स्वाहा सर्वेव देवयानैः अस्मिन् यज्ञे स्वदया मदन्तो ब्रुवन्तु ते तस्मान्नः ऊर्जं वहन्तिरमृतं घृतं पयः कीलालं परिसुतं स्वदास्थ तर्पयत मे पितॄन्नः पितृभ्यः स्वधायभ्यः स्वधा नमः पितामहेभ्यः स्वधायभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायभ्यः स्वधा नमः अक्षन्न पितरो मिदन्त पितरोति तृपन्त पितरः पितरः शुन्नद्वम्हा ये चेह पितरो ये च नेहयाश्च विद्वम्या ऊच न प्रविद्मम् त्वं वेतयति ते जातवेदः स्वधाभिर्जज्ञगुं सुकृतं जुकस्वान् मधुवातारिता यदे मधुक्षरन्ति सिन्धवः मार्दविन्नः सन्दवोखधैः मधुनक्तमुतो खसो मधुपार्थविकं रजः मधुद्यौरसो नः पिता मधुमानो वनस्पतिर्मधुमाधीयते तवष्टाम् साम्रायण गोत्रस्य रामचन्द्रजी प्रेतस्य 12 मासिक श्राद्धे एषते पिण्डते मया दीयते तवोपतिष्ठताम् न तेषां विद्यते भयम् कृष्ण कृष्ण कृपालोद्भवम् अगतीनां गतिर्भव संसारान्मग्नानां प्रसिद्ध पुरुषोत्तम नारायण सुरश्रेष्ठ तर्पणेनाथ प्रेतमोक्षप्रदो भवः हिरण्यगर्भ पुरुष व्यक्ताव्यक्तपुरुषस्वरूपिणे अस्य प्रेतस्य मोक्षार्थं सुप्रीतो भव सर्वदा अनादिनिधनो देव शङ्खचक्र गदाधरः अक्षय पुण्डरीकाक्ष प्रेतमोक्षप्रदो भवः अतसि पुष्पसङ्काशं पीतवासं समुच्यतां येन मश्यन्ति गोविन्द न तेषां विद्यते भयम्।